सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मध्यो वासुदेवपरायणः सर्वधर्मसनातनं न वासुदेवभक्तानां शुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिं भयं नैवोपजायते इमं सर्वमदीयाना श्रद्धा भक्तिसमन्वितः विजेतात्मा सुरक्षान्ति श्रीकृतिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे वासुदेवस्य वीर्येण विधृतानि महात्मनः प्रवेदं कृष्णस्य सदाचरम् इंद्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुं क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारप्रथमं परिकल्पते आचारप्रभो धर्मो धर्मस्य प्रभुरक्षितः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दन एको विष्णुर्महद्भूतं पृथक्भूतान्यनेकशः त्रिलोकान्यस्य भूतात्मा भुक्ते विश्वभुवव्ययः इमं सर्वं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्यैज्येत्पुरुषश्रेयं सुखानि च विश्वेश्वरमजं देवं जगतं प्रभवाप्ययं भजन् अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां भ्राता श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयो नमः इति व्यास उवाच वासनाद् वासुदेवस्य वासितं ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तु नमो नमः इति पार्वती उवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पंडितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच